यं ब्रह्मा वरुणेन्द्ररुद्रमरुता स्तुनुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन्न विदुसुरासुरगणा देवाय तस्मै नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सद्गुरु साईनाथ गुरवे नमः। सायं पूजनार्थे ध्यानम् आवाहनं समर्पयामि। चन्दनं त्वां गन्धर्वा अघनस्त्वां इन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान् यक्ष्माद्मुच्यते। चन्दनं समर्पयामि अक्षन्नमि मदं दह्यवप्रिया अधूघतो अस्तु घोतस्वभानवो विप्रानविष्टया मतिजोजान् विन्द्रते हरि अक्षदान् समर्पयामि। अहिरीव भुवै वर्जेति बाहुञ्जायां हेतिं परिबाधमानः हस्तगनो विषवान् मयूरान् निप्पितवान् भूमान् भूमाग्रधं परिपातु विषवताः हरिद्रादि कुङ्कुमनाना परिमल सकल सौभाग्यद्रव्याणि समर्पयामि। याः बलिर्जा अबला अमुक्ताजाश्च पुष्पिणीः बृहस्पते प्रसूतास्तानो मुञ्जन्वग्गोहसाः ऋतुकालोद्भवपुष्पं समर्पयामि। सायंकाले महानैवेद्यं निवेदयामि।